श्री पञ्चायुधस्तोत्रम्। स्फुरत्सहस्राराशिकातितीव्रं सुदर्शनं भास्करकोटितुल्यं शूरद्विषां प्राणविनाशि विष्णो शक्रं सदाहं शरणं प्रपद्ये। विष्णोर्मुखोत्तानिलपूरितस्य यस्य ध्वनिर्दानवतर्पहन्ता तं पाञ्चजन्यं शशिकोटिशुभ्रं शङ्खं सदाहं शरणं प्रपद्ये। हिरण्मयीं मेरुसमानसारां कौमोदकीं दैत्यकुलैर्हन्त्रीं वैकुण्ठवामाग्रकराग्रमृष्टां गदां सदाहं शरणं प्रपद्ये। यज्ञानिनादश्रवणात्सुराणां चेतांसि निर्मुक्तभयानि सद्यः भवन्ति दैत्याशनिबाणवर्षिः सार्गं सदाहं शरणं प्रपद्ये। रक्षोशूराणां कठिनोग्रगन्तक्षेदक्षरक्षोणितदिग्धसारं दम्नन्तकं नाम हरे प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये। इमं हरे पञ्चमहायुधानां स्तवं पठेत् योऽनुदिनं प्रभाते समस्तदुःखानि भयानि सत्यः पापानि नश्यन्ति शुकानि सन्ति। वने रणे चत्रुजलाग्निमध्ये यत्रुक्षयापट्सु महाभयेषु पठेद्वितं स्तोत्रम् अनाकुलात्मा सुखी भवेत् तत्कृतसर्वरक्षः। यच्चक्रशङ्खं गदगड्गसाङ्गिनं पीताम्बरं कौस्तुभवत्सलाञ्चितं श्रिया समेतोज्ज्वलशोभिताङ्गं विष्णुं सदाहं शरणं प्रपद्ये। जले रक्षतु वाराहः स्थले रक्षतु वामनः अटव्यां नारसिंहश्च सर्वतः पातु केशवः। इति श्रीपञ्चायुधस्तोत्रं सम्पूर्णम्।